शान्तं तिष्ठन् अकृतकवचः कन्दरपुटीकुटीरान्तप्रौढं नखरुचिसटालीं प्रकटयन् प्रचण्डं खण्डत्वं नयतु मम कामाक्षि तरसा तमोवेतण्डेन्द्रं तव चरणकण्ठीरवपतिः पुरस्तात् कामाक्षी प्रसुररसमाखण्डलपुरी पुरन्ध्रीणां लास्यं तव ललितमालोक्य शनकैः नखश्रीभिः स्मेरा बहुविधनुते नूपुररवै चमत्कृत्याशङ्के चरणयुगली चाटुरचनाः सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा निषिक्ता मारारे मकुटशशिरेखा हिमजलैः स्फुरन्ती कामाक्षी स्फुटरुचिमये पल्लवचये तवाधत्ते मैत्रीं पथिकसुदृशा पादयुगली नतानां सम्पत्ते अनवरतमाकर्षणजपः प्ररोहत् संसारा प्रसरगरिमस्तम्भनजपः त्वदीयः कामाक्षी स्मरहरमनोमोहनजपः पटीयान्नः पायात् पदनलिनमञ्जीरनिनदः वितन्विधानाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासं पशुपरिवृढप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पा परिसरं दृशानानद्यन्ते नलिनभवनारायणमुखाः प्रणामोद्यद्बृन्दारकमुकुटमन्दारकलिका विलोलल्लोलम्बा प्रकरमयधूमप्रचुरिमा प्रदीप्तः पादाब्ज द्युतिविततिपाटल्यलहरी कृशानुकामाक्ष्या मम दहतु संसारविपिनम् वलक्षासीरुक्षाधिपशिशु सदृक्षैतव नकैः जिगृक्षुर्दक्षत्वं सरसिरुहभिक्षुत्वकरणे क्षणान्मे कामाक्षी क्षपितभवसंक्षोभगरिमा वचो वैचक्षण्यं चरणयुगली पक्ष्मलयताम् समन्ता कामाक्षी क्षततिमिरसन्तानसुभगान् अनन्ताभिर्वाभि दिनमनुदिगन्तान् विरचयन् अहन्ताया हन्ता मम जडिमदन्तावलहरिः विभिन्तां सन्तापं तव चरणचिन्ता मणिरसौ दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्धो गङ्गाधरमहिषि कामाक्षि भजतां तमाकेतुर्माता स्तव चरणपद्मो विजयते नयन्तीं दासत्वं नलिनभवमुख्यानसुलभप्रदानादीनानाम् अमरतरुतौर्भाग्यजननीं जगज्जन्मक्षेमा क्षयविधुषु कामाक्षि पदयो धुरीणामिष्टेका स्तव भणितुम् आहो पुरुषिकाम् जनोऽयं सन्तप्तो जननि भवचण्डां सुकिरणै अलब्ध्वा एकं चैकं कणमपि पर्यज्ञानपयसः तमो मार्गे पान्था स्तव झटिति कामाक्षि शिशिरां पदाम्भोजच्छायां परमशिवजाये मृगयते
जगति अम्ब श्रीमन्नखः किरणचीनां सुखमयं वितानं बिभ्राणे सुरमकुटसङ्घट्टमसृणे निजारुण्यक्षौमा स्तरणवति कामाक्षि सुलभा बुधैः संविन्नारी तव चरणमाणिक्यभवने प्रतिमः कामाक्षी स्फुरिततरुणादित्यकिरणा श्रियो मूलद्रव्यं तव चरणमद्रीन्द्रतनये सुरेन्द्रासा मा पूरयति यदसौ ध्वान्तमखिलं धुनीते दिग्भागान् अपि च महसा पाटलयते महाभाष्यव्याख्या पटुशयनमारोपयति वा स्मरव्यापारेर्ष्या पिशुननिटिलं कारयति वा द्विरेफाणामध्यासयति सततं वाधिवसतिं प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्यगरिमा विवेकाम्भस्रोता स्नपनपरिपाटी शिशिरिते समीभूते शास्त्रा स्मरणहलसङ्कर्षणवसात् सतां चेतक्षेत्रे वपति तव कामाक्षिचरणो महासंवित्सस्य प्रकरवरबीजं गिरिसुते दधानो मन्दारा स्तबकपरिपाटीं नखरुचा वहन् दीप्तां सोणाङ्गुलिपटलचाम्पेयकलिकाम् अशोकोल्लासंना प्रचुरयतु कामाक्षिचरणो विकासी वासन्ता समय इव ते सर्वदयिते नखांसु प्राचुर्य प्रसुमरमरालालिधवलः स्फुरन्मञ्जीरोद्यन् मरकतः महस्सैवलयुतः भवत्याः कामाक्षी स्फुटचरणपाटल्यकपटो नदः सोणाभिख्यो नगपतितनूजे विजयते धुनानां पङ्कौघं परमसुलभं कण्टककुलै विकासव्यासङ्गं विदधदपराधीनमनिशं नखेन्दुज्योत्स्नाभि विशदरुचिकामाक्षि नितराम् असामान्यं मन्ये सरसिजमिदन्ते पदयुगं करीन्द्राय द्रुह्यति अलसगतिलीलासु विमलैः पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पदाम्भोजद्वन्द्वं तव तदपि कामाक्षि हृदयं मुनीनां सान्तानां कथमनिशमस्मै स्पृहयते निरस्ता सोणिम्ना चरणकिरणानां तव शिवे समिन्धाना सन्ध्या रुचिरचलराजन्यतनये असामर्थ्यादेनं परिभवितुमे तत्समरुचां सरोजानां जाने मुकुलयति शोभां प्रतिदिनम् उपादीक्षद्धाक्ष्यं तव चरणनामा गुरुरसौ मराळानां सङ्के मसृणगतिलालित्यशरणौ अतस्ते निस्तन्द्रं नियतममुना सख्यपदवीं प्रपन्नं पादोजं प्रतिदधति कामाक्षिः कुतुकं
दधानै संसर्गं प्रकृतिमलिनै षट्पदकुलैः द्विजाधीशश्लाघा विदुषु विदधद्भिर्मुकुलतां रजो मिस्त्रैः पद्मैः नियतमपि कामाक्षि पदयोः विरोधस्ते युक्तो विषमशरवैरी प्रियतमे कवित्वश्रीमिश्री करणनिपुणौ रक्षणचणौ विपन्नानां श्रीमन् नलिनमसृणौ सोणकिरणौ मुनीन्द्राणामन्तः करणशरणौ मन्दशरणौ मनोज्ञौ कामाक्ष्या दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्माद् अपि च करयोर्मुक्तिकरयोः नखश्रीभिर्ज्योत्स्ना कलिततुलयोस्ताम्रतलयोः निलीये कामाक्ष्या निगमनुतयोर्नार्किनतयोः निरस्तः प्रोर्मिला नलिनमदयोरेव पदयोः स्वभावादन्योन्यं किसलयमपीदं तव पदं मृदिम्ना सोणिम्ना भगवति दधाते सदृशतां वने पूर्वस्येच्छा सततमवने किन्तु जगतां परस्येत्थं भेदा स्फुरति हृदि कामाक्षि सुधियां कथं वाचालोऽपि प्रकटमणिमञ्जीरनिनदैः सदैवानन्द्रार्द्रान् विरचयति वाचं यमजनान् प्रकृत्या ते सोणा चविरपि च कामाक्षि चरणो मनीषा नैर्मल्यं कथमिव नृणां मां सलयते चलतृष्णावीची परिचलनपर्याकुलतया मुहुर्भ्रान्तस्तान्तः परमशिव वामाक्षि परवान् तितिर्षुः कामाक्षी प्रचुरतरकर्माम्बुधिममुं कदाहं लप्स्येते चरणमणिसेतुं गिरिसुते विशुष्यन्तां प्रज्ञा सरिति दुरितग्रीष्मसमया प्रभावेण क्षीणे सति मम मनः केकिनशुचा त्वदीयः कामाक्षी स्फुरितचरणाम्भोधमहिमां नभो मासाटोपं नगपतिसुते किं न कुरुते विनम्राणां चेतो भवनवलभिः सीम्निचरणा प्रदीपे प्राकाश्यं दधति तव निर्धूततमसी असीमा कामाक्षी स्वयमलघुदुष्कर्मलहरी विघूर्णन्ती शान्तिं शलभपरिपाटीव भजते विराजन्ति सुक्ति नखकिरणमुक्ता मणिततेः विपत्पाधोरासौ तरिरपि नराणां प्रणमतां त्वदीयः कामाक्षी ध्रुवमलघुवः निर्भववने मुनीनां ज्ञानाग्निरयमङ्घ्रिर्विजयते समस्तैः संसेव्या सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वस्त्री सुललितविपञ्ची कलरवैः
भवत्या भिन्धानो भवगिरिकुलं जृम्भिततमो बलद्रोही माता चरणपुरुहूतो विजयते वसन्तं भक्तानामपि मनसि नित्यं परिलसद् घनच्छायापूर्णं शुचिमपि नृणां तापशमनं नखेन्दुः ज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं नमाम्यः कामाक्ष्या चरणमधिकाश्चर्यकरणं कवीन्द्राणां नाना भणितिगुणचित्रीकृतवचः प्रपञ्चव्यापारा प्रकटनकला कौशलनिधिः अधः कुर्वन्नब्जं सनकभृगुमुख्यैर्मुनिजनैः नमस्यः कामाक्ष्या चरणपरिमेष्टि विजयते भवत्याः कामाक्षी स्फुरितपदपङ्केरुहभुवां परागाणां पूरै परिहृतकलं कव्यतिकरैः नतानामामृष्टे हृदयमुकुरे निर्मलरुचि प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षी द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः गृहीत्वा याथार्थ्यं निगमवच्चसां देशिककृपा कटाक्षार्कज्योति समितममता बन्धतमसः यतन्ते कामाक्षी प्रतिदिवसमन्तर्दृढयितुं त्वदीयं पत्पादाब्जं सुकृतपरिपाकेन सुजना जडानामप्यम्ब स्मरणसमये त्वच्चरणयो भ्रमन्मन्दक्ष्माभृत् घुमघुमितसिन्धुः प्रतिभटाः प्रसन्नः कामाक्षी प्रसवमधरस्पन्दनकरा भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवादः कर्तुं किमिव यति ते केळिगमने भवस्त्वैवानन्दं विदददपि कामाक्षि चरणो भवत्यस्तद्रोहं भगवति किमेवं वितनुते यदत्यत्यं ताम्यति अलसगतिवार्तस्वपि शिवे तदेतत् कामाक्षी प्रकृतिमृदुलन्ते पदयुगं किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते मनोरङ्गे मत्के विबुधजनसम्मोदजननी सरागव्यासङ्गा सरसमृदुसञ्चारसुभगा मनोज्ञा कामाक्षी प्रकटयतु लास्यप्रकरणं रणन्मञ्जीराते चरणयुगळे नर्तकवधूः परिष्कुर्वन्मातः पशुपत्तिकपर्धं चरणराट् पराचामृत्पद्मं परमभणितीनां च मकुटं भवाख्ये पाथोदौ परिहरतु कामाक्षी ममतापराधीनत्वं मे परिमुषितपाथो जमहिमा
प्रसूनै सम्पर्कात् अमरतरुणी कुन्तलभवै अभीष्टानां दानात् अनिशमपि कामाक्षि नमतां स्वसङ्गात् कङ्केली प्रसवजनकत्वेन च शिवे त्रिधा दत्ते वार्तां सुरभिरिति पादो गिरिसुते महामोहस्तेन व्यतिकरभयात् पालयति यो विनिक्षिप्तं स्वस्मिन् मुनिजनमनोरत्नमनिशं सरागस्योद्रेक सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किशलयरुचिं चोरयति ते सदा स्वादुङ्कारं विषयलहरीशालिकणिकां समास्वाद्यश्रान्तं हृदयसुखपोतं जननि मे कृपाजाले फालेक्षणमहिषि कामाक्षी रभसात् गृहीत्वा रुन्धित स्तवपदयुगी पञ्जरपुटे धुनानं कामाक्षी स्मरणलवमात्रेण जडिमा ज्वरप्रौढिं गूढा स्थितिनिगमनै कुञ्जकुहरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिना चिरादन्विष्यन्त तव चरणसिद्धौषधमिदं रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मदिततिमिराभ्यां नखरुचा निधेयाभ्यां पत्या निजशिरसि कामाक्षी सततं नमस्ते पादाभ्यां नളിनमृदुलाभ्यां गिरिसुते सुरागेराकेन्दु प्रतिनिधिमुखे पर्वतसुते चिरालभ्ये भक्त्या समधनजनानां परिषदा मनोभृङ्गो मत्कः पदकमलयुग्मे जननी ते प्रकामं कामाक्षि त्रिपुरहरवामाक्षि रमतां शिवे संविद्रूपे शशिशकलचूडा प्रियतमे सनैर्गत्या गत्या जितिसुरवरेभे गिरिसुते यतन्ते सन्तस्ते चरणनलिनालानयुगळे सदा बद्धं चित्ता प्रमदकरियूथं दृढतरं यशस्सूते माता मधुरकवितां पक्ष्मलयते श्रियं धत्ते चित्ते कमपि परिपाकं प्रधयते सतां वासग्रन्थिं शिथिलयति ते किं न कुरुते प्रसन्ने कामाक्ष्या प्रणतिपरिपाटी चरणयोः मनीषां माहेन्द्रीं ककुभमिव ते कामपि दशां प्रधत्ते कामाक्ष्या चरणतरुणादित्यकिरणः यदीये सम्पर्के धृतरसमकरन्दा कवयतां परिपाकं धत्ते परिमलवती सूक्तिनलिनी पुरा मारारातिः पुरमजयदम्बस्तव सतैः प्रसन्नायां सत्यां त्वयि तुहिनशैलेन्द्रतनये अतस्ते कामाक्षी स्फुरतु तरसा कालसमये समायाते माता मम मनसि पादाब्जयुगलं पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्ते भ्रान्तं कृतकरहितानां परिभृडे जनानामानन्दं
जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षि प्रतिदिनमहं नौमि विमलम् इदं यः कामाक्ष्या चरणनलिनस्तोत्रशतकं जपे नित्यं भक्त्या निखिलजगदाह्लादजनकं स विश्वेषां वन्द्यः सकलकविलोकैकतिलका चिरं भुक्त्वा भोगान् परिणमति चिद्रूपकलयः। पादारविन्दशतकं समाप्तम्।